देव्युवाच भुवनेश्याश्च देवेश या या विद्याः प्रकाशिताः श्रुताश्चाधिगताः सर्वाः श्रोतुमिच्छामि साम्प्रतम् त्रैलोक्यमङ्गलम् नाम कवचम् यत्पुरोदितम् कथयस्व महादेव मम प्रीतिकरम् परम्। ईश्वर उवाच पार्वती शृणु वक्ष्यामि सावधानावधारय त्रैलोक्यमङ्गलम् नाम कवचम् मन्त्रविग्रहम् सिद्धिविद्यामयम् देवि सर्वैश्वर्यप्रदायकम् पठनाद्धारणान्मर्त्यः त्रैलोक्यैश्वर्यवान् भवेत्। त्रैलोक्यमङ्गलस्यास्य कवचस्य ऋषिः शिवः छन्दो विराट् जगद्धात्री देवता भुवनेश्वरी धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः ह्रीं बीजं मे शिरः पातु भुवने शीललाटकम् ऐं पातु दक्षनेत्रं मे ह्रीं पातु वामलोचनम् श्रीं पातु दक्षकर्णं मे त्रिवर्णात्मा महेश्वरी वामकर्णं सदा पातु ऐं घ्राणं पातु मे सदा ह्रीं पातु वदनं देवी ऐं पातु रसनां मम वाक् त्रिपुरा त्रिवर्णात्मा कण्ठं पातु परात्मिका श्रीं स्कन्धौ पातु नियतम् ह्रीं भुजौ पातु सर्वदा क्लीं करौ त्रिपुरेशानी त्रिपुरैश्वर्यदायिनी श्रीं पातु हृदयं ह्रीं मे मध्यदेशं सदावतु क्रों पातु नाभिदेशं सा त्र्यक्षरी भुवनेश्वरी सर्वजीवप्रदा पृष्ठं पातु सर्ववशङ्करी ह्रीं पातु गुह्यदेशं मे नमो भगवती कटिम् माहेश्वरी सदा पातु सक्थिनी जानुयुग्मकम् अन्नपूर्णे सदा पातु स्वाहा पातु पदद्वयम् सप्तदशाक्षरी पायात् अन्नपूर्णाखिलम् वपुः तारम् माया रमा कामः षोडशार्णा ततः परम् शिरस्था सर्वदा पातु विंशत्यर्णात्मिका परा तारम् दुर्गे युगम् रक्षिणी स्वाहेति दशाक्षरी जय दुर्गा घनश्यामा पातु माम् पूर्वतः सदा माया बीजादिका चैषा दशार्णा च तथा परा उत्तप्त काञ्चनाभासा जय दुर्गा न लेवतु तारम् ह्रीं दुर्गायै नमः अष्टवर्णात्मिका परा शङ्खचक्रधनुर्बाणधरा माम् दक्षिणेवतु महिषमर्दिनी स्वाहा वसुवर्णात्मिका परा नैऋत्याम् सर्वदा पातु महिषासुरनाशिनी माया पद्मावती स्वाहा पश्चिमे माम् सदावतु पाशाङ्कुशपुटा माया पाहि परमेश्वरि स्वाहा त्रयोदशार्णा ताराद्या अश्वारूढानि लेवतु सरस्वती पञ्चशरे नित्यक्लिन्ने मदद्रवे स्वाहा चत्र्यक्षरी नित्या मामुत्तरे सदावतु तारम् माया च कवचम् खेचरक्षेत्ततो वधूः हुं क्षें ह्रीं फट् महाविद्या द्वादशार्णाखिलप्रदा त्वरिताष्टादिभिः पायात् शिवकोणे सदा च माम् ऐं क्लीं सौः सततं बाला मामूर्ध्वदेशतोऽवतु विद्वन्ता भैरवी बाला भूमौ माम् सर्वदावतु इति ते कवचम् पुण्यम् त्रैलोक्यमङ्गलम् परम् सारात् सारतरम् पुण्यम् महाविद्यौघविग्रहम् अस्य हि पठनान्नित्यम् कुबेरोऽपि धनेश्वरः